विषये अस्माभिः अनुकूलते तदतिरिच्य वक्तव्यमिति भवति आदर्शम्। वस्तुतः वक्तव्यं चेत् तत्प्रबन्धे यद् आरब्धा तदानीम् अस्मत् गुरुचरणे यदुक्तं तदेव अधुना वक्तव्यमिति। तत्र सभा आयोजनीया इति अत्र सङ्कल्पः कृतः। अस्माभिः पृष्टं किं किं कर्तव्यम् इति। तर्हि इदम् एकम् उक्तं। तत्र लौकिककार्यक्रमः यः अस्तु, इदं मनसि सदा वक्तव्यं यत् तत्र एकैकोऽपि सरस्वती अवताररूपा कुम्भा सरस्वती इति भाव्येन भवद्भिः भाव्यं। तदा कर्तुं शक्यते चेत् अहम् आरम्भं करोमि। ते धनार्थं वा ख्यात्यर्थं वा आगच्छन्ति इति भवतां मनसि अस्ति चेत् सभा नास्ति इति भवतां वयं तावत् अन्यत्र व्यापृता भवतामपि केनचन पुण्यवशेन अत्र आशा आगता गुरुचरणे प्रोत्साहिताश्च। तैः किं कृतं भवतामपि विद्या सम्पादनीया चेत् एक एव मार्गः। एते पुरुषाः पूजनीयाः सरस्वती साक्षात् सरस्वतीभावेन पूजनीयाः इति। तत् अस्माभिः यावत् परिपालितम् इति न जाने, परन्तु मनसि पुनः पुनः तद्वाक्यम् अधुना तैः यादृशरीत्या उक्तं तद्ध्वनिमपि स्मरामि। तत् मनसि निधाय अत्र भवताम् आगमनम् अत्र यदा सभा कदा आरभ्यते प्रायेण नवरात्रिसमये एव अस्माभिः चिन्त्य अस्मिन् दिने भवतु एतत् भवतु इति अत्र सर्वे क्रियते। अत्र कार्यक्रमे यत्किमपि न्यूनादिकम् अस्ति चेत् क्षन्तव्याः, परन्तु अस्माकं मनसि भावः एवं गुरुभिः आदिष्टं सर्वे पुंरूपा सरस्वत्यः तथा भाव्यम् इत्येव आदिष्टं। तदनुसारेण अस्माभिः यत्किमपि किञ्चित् क्रियते इति पुनः एवम् आगत्य अस्मान् अनुगच्छन्ति। एवं विषयनिर्देशोऽपि तैः आदिष्टप्रकारेण अस्माभिः क्रियते। यत् अस्माभिः अधुना पठ्यते पूर्वं पठितं विस्मृतं च तदर्थं पुनः पुनः एवं श्रोतव्यं कथम् अत्र उपपादनीयम् इति अभ्यासार्थमपि इयं सभा अस्माकं भविष्यति इत्यपि अहम् एकवारं निवेदयामि। उपरि कार्यक्रमः